यस्य यस्य सर्वे सर्वे समारंभाः समारंभाः समारं काम काम संकल्प संकल्प वर्जिताः वर्जिताः ज्ञान ज्ञान अग्नि अग्नि दग्ध दग्ध कर्माणं कर्माणं तम ुः पण्डितम् पण्डितम् बुधाः बुधाः यस्य सर्वे समारम्भाः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः कामसङ्कल्पवर्जिताः निदग्धकर्माणम् ज्ञानाग्निदग्धकर्माणम् तमाहुः पण्डितम्बुधाः तमाहुः पण्डितम्बुधाः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणम् तमाहुः पण्डितम्बुधाः ज्ञानाग्निदग्धकर्माणं तमाः पण्डितम्बुधाः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणम् तमाहुः बुधाः यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः

ಯಾರನ್ನು ಜ್ಞಾನಿ ಎಂದು ಕರೆಯುತ್ತಾರೆ ಎಂದರೆ ಯಾರ ಪ್ರತಿಯೊಂದು ಕ್ರಿಯೆಯು ಭೌತಿಕ ಸುಖದ ಬಯಕೆಯಿಂದ ಮುಕ್ತವಾಗಿದೆಯೋ ಮತ್ತು ಯಾರು ದೈವಿಕ ಜ್ಞಾನದ ಬೆಂಕಿಯಲ್ಲಿ ಕೆಲಸದ ಪ್ರತಿಕ್ರಿಯೆಗಳನ್ನು ಸುಟ್ಟು ಹಾಕುತ್ತಾರೋ ಅವರನ್ನು

न एव एव किञ्चित् किञ्चित् करोति करोति सः सः त्यक्त्वा कर्मफलासङ्गम् त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः नित्यतृप् निराश्रयः कर्मण्यभिप्रवृत्तोऽपि कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः नैव किञ्चित् करोति सः त्यक्त्वा कर्मफलासङ्गम् नित्यतृप् निराश्रयः त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः कर्मण्यभिप्रवृत्तोऽपि ित् करोति सः त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः त्यक्त्वा कर्मफलासङ्गम् नित्यतृप्त तो निराश्राया हा कर्मन्य नैव किंचित् करोति सा हा। Such people, having given up attachment to the fruits of their actions, are always satisfied and not dependent on external things. Despite engaging in activities, they do not do anything at all. ಅಂತಹ ಜನರು ತಮ್ಮ ಕ್ರಿಯೆಗಳ ಫಲಗಳ ಮೇಲೆ ಆಸೆಯನ್ನು ಬಿಟ್ಟು ಯಾವಾಗಲೂ ಸಂತೃಪ್ತರಾಗಿರುತ್ತಾರೆ ಮತ್ತು ಬಾಹ್ಯ ವಸ್ತುಗಳ ಮೇಲೆ ಅವಲಂಬಿತರಾಗಿರುವುದಿಲ್ಲ ಚಟುವಟಿಕೆಗಳಲ್ಲಿ ತೊಡಗಿದ್ದರೂ ಅವರು ಏನನ್ನೂ ಮಾಡುವುದಿಲ್ಲ ही निराशी ही निराशी यत यत चित्त चित्त आत्मा आत्मा त्यक्त त्यक्त सर्व सर्व परिग्रह परिग्रह शारीर शारीर केवलम केवलम कर्म कर्म कर्मों कर्मों, कुर्वन चारीरं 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 कुर्वन् न न आप्नोति आप्नोति किल्बिषम् किल्बिषम् निराशीर्यतचित्तात्मा निराशीर्यतचित्तात्मा त्यक्त सर्वपरिग्रहः त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म शारीरम् केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् कुर्वन्नाप्नोति किल्बिषम् निराशीर्यतचित्तात्मा त्यक्त सर्वपरिग्रहः निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् निराशीर्यतचित्तात्मा त्यक्त सर्वपरिग्रहः शारीरम् केवलम् कर्म कुर्वन्नाप्नोति किल्बिषम् निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः ಶಾರೀರಂ ಕರ್ಮ ಫ್ರೀ ಫ್ರಮ್ ಎಕ್ಸ್ಪೆಕ್ಟೇಷನ್ಸ್ ದ ದ ಸೆನ್ಸ್ ಆಫ್ ಓನರ್ಶಿಪ್ ದಟ್ ಮೈಂಡ್ ಮೈಂಡ್ ವಿತ್ ಇಂಟೆಲೆಕ್ಟ್ ಫುಲ್ಲಿ ದೇ ಇನ್ಕರ್ ನೋ ಈವನ್ ದೋ ಪರ್ಫಾರ್ಮಿಂಗ್ ಿಂಗ್ ಬೈ ದೇರ್ ಬಾಡಿ ನಿರೀಕ್ಷೆಗಳು ಮತ್ತು ಮಾಲೀಕತ್ವದ ಅಂದರೆ ನನ್ನದು ಎಂಬ ಪ್ರಜ್ಞೆಯಿಂದ ಮುಕ್ತವಾಗಿ ಮನಸ್ಸು ಮತ್ತು ಬುದ್ಧಿಯನ್ನು ಸಂಪೂರ್ಣವಾಗಿ ನಿಯಂತ್ರಿಸಿ ಅವರು ತಮ್ಮ ದೇಹದಿಂದ ಕ್ರಿಯೆಗಳನ್ನು ಮಾಡಿದರೂ ಯಾವುದೇ ಪಾಪವನ್ನು ಅನುಭವಿಸುವುದಿಲ್ಲ